हरि ओम गणानां त्वा गणानां त्वा गणपतिं त्वा गणानां त्वा गणपतिं त्वा गणपतिं हवामहे गणपतिं त्वा गणपतिं हवामहे गणपतिं हवामहे कविं हवामहे गणपतिं हवामहे कविं गणपतिमिति गणापतिं हवामहे कविं हवामहे कविं कवीनां कविं हवामहे कविं कवीनां उपमश्रवस्तमं कवीनां कविं कवीनां उपमश्रवस्तमं कवीनां उपमश्रवस्तमं विद्युपमश्रवहातं ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजं ब्रह्मणः ज्येष्ठराजमिति ज्येष्ठा राजं ब्रह्मणां ब्रह्मणस्पदे पदे ब्रह्मणस्पदे पदे ब्रह्मणस्पदापदे ब्रह्मणस्पदा पदापदे पदानो न आपदे पदानः आनो न आनशृण्वन् शृण्वन् आनशृण्वन् न शृण्वन् शृण्वन्नो न शृण्वन्नोदिभिरोदिभिः शृण्वन्नो न शृण्वन्नोदिभिः शृण्वन्नोदिभिः सेदसेदोदिभिः शृण्वन्नोदिभिः सेदा ओदिभिः सेदसेदोदिभिरोदिभिः सेदसादरगुं सादरगुं सेदोदिभिरोदिभिः सेदसादरम् ओदिभिरित्योदिभिः सेदसादरगुं सादरगुं सेदसेदसादरम् सादनमिति सादनम् प्रणो नः प्रणो देवी नः प्रणो देवी नो देवी नो देवी सरस्वती देवी नो देवी सरस्वती देवी सरस्वती वाजेभिर्वाजेभिः सरस्वती देवी सरस्वती वाजेभिः सरस्वती वाजेभिर्वाजिनीवती वाजेभिः सरस्वती वाजेभिर्वाजिनीवती वाजेभिर्वाजिनीवती वाजिनीवतीति वाजिनीवती धेनाम वित्रिय वित्रियवत्ववत्ववित्रियधेनां अवित्रियवत्ववत्ववित्रियवधू अवत्वित्यवधू आनो न आनो दिवो न आनो दिवः नो दिवो नो दिवो बृहतो दिवो नो दिवो बृहदः दिवो बृहतो दिवो बृहदः पर्वतात् बृहतो दिवो बृहदः पर्वतात् बृहदः पर्वतादा बृहदः पर्वतादा सरस्वती पर्वतादा सरस्वती सरस्वती जता सरस्वती जता गन्तु जता सरस्वती जता गन्तु यजता गन्तु यज्ञं गन्तु यज्ञं यज्ञमिति यज्ञं हवं देवी हवं देवी जुजुषाणा देवी हवं देवी जुजुषाणा देवी जुजुषाणा देवी जुजुषाणा घृताची जुजुषाणा देवी जुजुषाणा घृताची जुजुषाणा घृताची शिक्मागुं घृताची जुजुषाणा घृताची शिक्मां घृताची शिक्मां घृताची शिक्मान्नो न शिक्मां घृताची शिक्मान्नः शिक्मान्नो न शिक्मां नो वाचं न शिक्मां नो वाचं नो वाचमुषति वाचं नो वाचमुषति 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 शृणोतु वाचमुषति शृणोतु उषिति शृणोतीति शृणोतु अमृत एव सुवर्गे लोके प्रतिष्ठति शतमानं भवति शतायुः पुरुषस्य तेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति पुष्ट्यैवा एतद्ध्रुवं यदजा संवत्सरस्यान्यान् पशून् परिप्रजायते वस्ताजनमध्यवरोहति पुष्ट्यामेव प्रजनने प्रतिष्ठति आयुष्मन्तं वर्चस्वन्तम् अधो अधिपतिं दिशाम् अस्याः पृथिव्या अध्यक्षम् इममिन्द्रपुरुषभं कृणु शतमानं भवति शतायुः आयुष्येवेन्द्रिये प्रतिष्ठति सत्यमन्त्रार्थाः सत्याः सन्तु वेदोक्तं परिपूर्णमायुष्यमस्तु आचन्द्रार्कं वंशाभिवृद्धिरस्तु अस्य गृहे श्रीमहालक्ष्म्याः शैलसिद्धिरस्तु समस्तसन्मङ्गलानि भवन्तु सर्वकार्येषु दिग्विजयसिद्धिरस्तु शुभपरम्परावाप्तिरस्तु समस्तसन्मङ्गलानि भवन्तु మా పెద్ద మనవాడండి మా పెద్ద కుమారుడి పెద్ద కొడుకు పెళ్ళయింది వాడి కొడుకు నాకు ముని మనవాడు వాడు
ఇప్పుడు వాడి దగ్గర కూర్చున్నవాడు నా ముని